भागो वेगवानमिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः निस्तारस्तावरस्तानं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः वत्सरो वत्सरो वत्सीरत्नगर्भोधनेश्वरः ज्ञानगम्यः पुरातनः शरीरभूतविद्भोक्ता कपीन्द्रो भूरिदक्षिणः जीवो विदिता साक्षी मुकुन्दो मितविक्रमः नन्दनोनन्दः सत्यधर्मात्रिविक्रमः महर्षि कविराचार्य कृतज्ञो विरगिरीपतिः मुख्यो कबीरो गहनो गुप्तश्चक्रगदाधरः कुमलेशयः रोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः सक्षस्कन्दस्यानन्दो चक्षुर्णीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः विजितात्मा विधेयात्मा सत्कीर्तिश्चेति संशयः उदीर्णः सर्वतश्चक्षुर्णीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकव्यापीनेकात्मा नेककर्मकृत वत्सरो वत्सरो वत्सीरत्नगर्भोधनेश्वरः धर्मविद्धर्मविद्धर्मे सुदक्षरमक्षरम् भगवान् भगवानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्व्यतिसत्तमः सुदक्षान्तो निष्ठाशान्तिपरायणम् शुभाङ्गशान्तिदस्पृष्टा कुमुदकुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो शुद्धात्मा वृषोदनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कामदेवः कामपालः कामी कान्तकृतागमः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः दृष्टो दत्तरो धापराजिता विश्वमूर्तिर्महामूर्तिर्निधामेति जोधन्यस्तत्यते मेधाधराधरः उद्भवः सोमनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता महेज्यश्चक्रः सत्रं सदां गतिः सर्वदर्शे मुक्तात्मा सर्वज्ञो स्वपशो व्यापीनैकात्मा नैककर्मकृत वत्सलो वत्सरो वत्से रत्नगर्भोधरेश्वरः धर्मकृद्धर्मे सदक्षरः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कुपेन्द्रो दन्तात्मा महोदतिशियोऽन्तकः अजो महारः स्वाभाव्योजितामित्रप्रमोदनः व्यग्रोनैकः शृङ्गोग्धाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्बाहुश्चतुर्भेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा कुशारङ्गस्तुस्तुवर्कतो योगी योगेशः सर्वकामदः नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलबाणये नमः ॐ कट्वाङ्गिने नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवाप्रियाय नमः ग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमयाय नमः ॐ महन्नेत्रविदे नमः ॐ अव्यक्ताय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः।